once, or Saturday, Sunday, we will record also Canto 3. Canto 4 भी सिर्फ 5 श्लोक है, important verses, so that will also be finished. So, Hare Krishna, Prabhuji, we are live. at the screen, I am not able to see anything. It is visible, yes. Prabhuji, Hare Krishna. Yes, now I. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. We are going to learn important verses from Canto 4 of Bhagavatam, the creation of the fourth order. In that, chapter 3 talks between Lord Shiva and Sati. The important shloka starts with 4.3.23. Repeat after me. Sattvam Vishuddham Vasudeva Shabditam Yat Iyate Tatra Puman Apavritaha Sattve Cha Tasmin Bhagavan Vasudevaha Hi Adhokshajaha Me Namasa Vidhiyate. Line by line. Sattvam Vishuddham Vasudeva Shabditam Yadiyate Tatra Puman Apavritaha. ये सब निकाल दे। एक दो थोड़ा भिगो के फिर डालना। Somebody is talking in between, please. Sattve cha tasmin Bhagavan Vasudevaha Yadokshajo me namasa vidhiyate. Sattvam Vishuddham Vasudeva Shabditam Yadiyate Tatra Puman Apavritaha. Sattvam Vishuddham Vasudeva Shabditam Sattve cha tasmin Bhagavan Vasudevaha Yadokshajo me namasa vidhiyate. Pura shlok. Sattvam Vishuddham Vasudeva Shabditam Yadiyate Tatra Puman Apavritaha. Sattve cha tasmin Bhagavan Vasudevaha Yadokshajo me namasa vidhiyate.
सत्त्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्पुमान् अपावृतः सत्त्वे च तस्मिन् भगवान् वासुदेवः अयदोक्षजीवी नमसा विधीयते। Translation. I am always engaged in offering obeisance to Lord Vasudeva in pure Krishna consciousness. Krishna consciousness is always pure consciousness in which the Supreme Personality of Godhead, known as Vasudeva, is revealed without any covering. So let us learn this in the tune. Sattvam Vishuddham Vasudeva Shabditam सत्त्वं विशुद्धं वसुदेव शब्दितं Sattvam Vishuddham Vasudeva Shabditam सत्त्वं विशुद्धं वसुदेव शब्दितं Yadiyate Tatra Puman Apavritah यदीयते तत्र पुमान् अपावृतः Yadiyate Tatra Puman Apavritah यदीयते तत्र पुमान् अपावृतः Tattve cha tasmin Bhagavan Vasudevah सत्त्वे च तस्मिन् भगवान् वासुदेवः Sattve cha tasmin Bhagavan Vasudevah सत्त्वे च तस्मिन् भगवान् वासुदेवः Yadokshjo me namasa vidhiyate यदोक्षजोमे नमसा विधीयते Yadokshjo me namasa vidhiyate यदोक्षजोमे नमसा विधीयते दो लाइन सत्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्र पुमान् अपावृतः सत्त्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्र पुमान् अपावृतः सत्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्र पुमान् अपावृतः सत्त्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्र पुमान् अपावृतः तत्त्वे च तस्मिन् भगवान् वासुदेवः यदोक्षजो मे नमसा विधीयते तस्मिन् भगवान् वासुदेवः यदोक्षजो मे नमसा विधीयते तत्त्वे च तस्मिन् भगवान् वासुदेवः यदोक्षजो मे नमसा विधीयते तस्मिन् भगवान् वासुदेवः पूरा श्लोक सत्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्र पुमान् अपावृतः सत्त्वे च तस्मिन् भगवान् वासुदेवः यदोक्षजो मे नमसा विधीयते
सत्त्वं विशुद्धं वसुदेव शक्तिधं यदीयते तत्त्वान् अपावृता ये च तस्मिन् भगवान् वासुदेवः नमसा नमसा विधीयते। पूरा श्लोक one more time. सत्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्र पुमान् अपावृतः सत्त्वे च तस्मिन् भगवान् वासुदेवः यदोक्षजो मे नमसा विधीयते। विशुद्धं वसुदेव शक्तिधं यदीयते तत्त्वान् अपावृता सत्त्वे च तस्मिन् भगवान् वासुदेवः यदोक्षजो नमसा विधीयते। नमसा विधीयते। वर्ष दिखाना। We'll try to complete whatever we can. This is chapter 22, Prithu Maharaj's meeting with the four Kumaras. 4.22.39. Yat pada पाद pankaja पंकज palasha पलश palasha पलाश vilasa विलास bhaktya भक्ष karma कर्म आशायम आशयम आशयम् ग्रथितम ग्रथितम् उद्ग्रथयन्ति ग्रथयन्ति सन्तः सन्तः तत्वत् तत्त्वं न रिक्त मतयः नारिक्तमतयः यतयः यतयः अपि अपि रुद्ध रुद्र श्रोतगणाः श्रोतगणाः तम् अरणम् तम् अरणं भज भज वासुदेवम् वासुदेवम् यत्पादपङ्कज यत्पादपङ्कज पलाश विलास भक्त्या यत्पादपङ्कज पलाश विलास भक्त्या Each line will say it twice. थोड़ा बड़ा शब्द है. यत्पादपङ्कज पलाश विलास भक्त्या यत्पादपङ्कज पलाश विलास भक्त्या कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः कर्मशयं गृहीतयन्ति कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः कर्माशयं ग्रथितम् उद्ग्रथयन्ति सन्तः तद्वन्न रिक्तमतयो यतयोऽपि रुद्ध तद्वन्न रिक्तमतयो यतयोऽपि रुद्ध तद्वन्न रिक्तमतयो यतयोऽपि रुद्ध
तद्वन्न तद्वन्न रिक्तमतयो रिक्तमतयो यतयो यतयोऽपिरुद्धा विरुद्ध श्रोतो गणांस्तम् अरणं भज वासुदेवम् स्रोतो गणास्तम् गणास्तमरणं हरणं भज वासुदेवम् वासुदेवम् श्रोतो गणास्तम् अरणं भज वासुदेवम् श्रोतो श्रोत्रो गणास्तम् गणास्तम् अरणं अरणं भज भज वासुदेवम् वासुदेवम् दो लाइन यत्पाद पंकज पलाश विलास भक्त्या कर्माशयं ग्रथितम् उद्घ्रतयन्ति सन्तः यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितं उद्घ्रटयन्ति सन्तः तद्वन्न रिक्तमतयो यतयोऽपि रुद्ध श्रोतो गणांस्तमरणं भज वासुदेवम् तद्वनानरिक्तमतयो यतयोऽपि रुद्रा स्तोत्रो गणस्तम् अरणं वासुदेवम् पूरा श्लोक यत्पाद पंकज पलाश विलास भक्त्या कर्माशयं ग्रथितम् उद्घ्रटयन्ति सन्तः तद्वन्न रिक्तमतयो यतयोऽपि रुद्ध श्रोतो गणांस्तमरणं भज वासुदेवम् यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितम् उद्घ्रटयन्ति सन्तः तद्वननरिक्तमतयो यतयोऽपि श्रोतो गणास्तम् अरणं भज वासुदेवम्. Translation: The devotees who are always engaged in the service of the toes of the lotus feet of the Lord can very easily overcome hard-knotted desires for fruitive activities. Because this is very difficult for the non-devotees, the jnanis and the yogis, although trying to stop the waves of sense gratification, cannot do so. Therefore, you are advised to engage in devotional service of Krishna, the son of Vasudeva. We will learn this in the tune in the next class. आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा. अब ध्यान से सुनिए दोनों श्लोक, पिछले कैंटो के एक श्लोक और ये कैंटो के एक श्लोक. 3.33.7 अहो बत श्वपचोतो गरीयान् यज्जिवाग्रे वर्तते नाम तुभ्यं ते पुस्तपस्ते जुहुवुस्सस्नुरार्याः ब्रह्मानुचुर्नाम गृह्णन्ति ये ते. 4.3.23 सत्वं विशुद्धं वसुदेव शब्दितं यदीयते तत्र पुमान् अपावृतः सत्वे च तस्मिन् भगवान् वासुदेवः यदोक्षजो मे नमसा विधीयते. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama,
Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama Rama Rama, Hare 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 Krishna.